ध्यादा नंदे दत्तगा जनुसन्निभम चतुर्भुज महाका सर्वाभरणूषित उत्तमंगणनाथ सर्तन संपत्क शुभम भक्तावीष प्रदंत्म गणपतये नम गच्छ आत्रगछ गंजा राजाचिस्वरा अनाथना सर्वर्वज गौरीगर्भस अनाधिपत नम आवाहनंदमर्पयाम्हामर्पया पाद वाद्यम वाद्यम हस्त अघ्यमुख निवर्पया स्नयामे वह स्थान तना चाक्षसमस्त भाजे तेहनत स्मारंग शिक्षा जनयधा तस्वर्पया स्नाशुद्ध आचमनीमर्पया वस्त्रभस्त्र अभीचंद्र भक्त्याणाधिय वस्त्र अक्षतापया यज्ञोपेदोंवित्रमजादयुष्यमग्रिय मृतम्ञोदस्तेज गुणाधि नम यो वेद्यक्षता मर्पया गंध्त्राधर्षा चबुष्टांगषिणी ईश्वरी द्रवभूतनाम रूपये श्री श्रीगंधाध्यक्षता मर्पयाम सामंगलियमधरमागेन्द्र्य सौभाज्योत्मधस्त विपरीत नलांगनाध्यक्षता मर्पयामी क्षत पूजया ओं भद्रंगणेसुण देवा भद्रंबस नाक्षिद्रा स्थि सुत स्तनुम देव त्रृंदा स्वस्तिद्र वृद्धस्रवा स्वस्तिर पूछा विश्वद स्वस्ति नस्ताक्ष स्वस्ति न बृहस्पतिदधा ओं शातिशातिशातिम्ल नमस्ते गणपत म क्षंदमसीमेंवलंगम कवल धर्ता केवर्ताम सर्व खल ब्रह्मासी रामसाक्षादात्मा नित्यं वर्मचमी सत्यं वचमी अवतपम आम अवक्तारम अवश्रवतारम अवदातारम अवद्धतारम अवानोचा नमवदिश्यम अपश्चाततु अप्रस्तातु अवतरतातु अवलक्षणातातु अवचोर्थ्वातातु अवधरतातु सर्वतो मां बाहिबाहि समंतातु त्वं वाङ्मयस्त्वंच

त्वं शक्तित्रयात्मगः त्वां योगिनाध्यायेन्द्रनित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं गणादीन् ब्रह्मभुवस्वरो वर्णादीन् वर्णादीन्दरम् अनुस्वारः परतरः अर्धेन्दुलजं तारेणरुद्धम् एतत्त्वमनस्वरूपम् ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहितासन्धिः तईषा गणेश विद्या गणक ऋषि ऋचरद्गायत्री छंदी महागणपतिर्देवता ओं गं गंग गणपत नम एगद्ताये वक्रदंडाधीमहै तन्ना दंति प्रचोदया तो मेघ दंद्रहस्तंकुशधारिणम्ज वर्दस्तभ्राणमशध्वज रक्त लोदर्णगम रक्तवाजम रक्तगंधान्लिप्तांग रक्त सुबोजित भक्तान कंपन देंचदम आविर्भूतिपुर ये व्या्याय सौ नितम स योगी योगिनामर नमो ब्रातपत नमो गणपत नम प्रमधपत नमस्ते लंबोदरायदंध विघ्न विनादायद नमो नम भाद्रिवंद गणाधिपत नम सुखाय नम ऐगदंधाए नम कपिलाय नम गजकर्णिकाय नम लंबोदराय नम विकटा नम विघनराजय नम धूमगेतवये नम गणाधिवाय नम गण्यक्ष नम फालचंद्राय नम गजाए नम वक्रदुंडा नम शूर्पर्नाय नम हेरम्बाय नमः स्कन्दपुरय नमः सर्वसिद्धिप्रदायगामः कुमारगुरवे नमः गणाधिपतये नमः नानावधगरपरिबलपत्र पुष्पाक्षदान्तुमर्पयामि धूपम्

विद्यारंभे विवाहित प्रवेश निर्गमेध संग्रामेत्र कार्येषु विघ्न सस्रजा इथे नत्पुरुषाय विघ्नैव कृदुंडाय धीमहि तन्नो दंतिः प्रचोदयात् गणाधिपते नमः यदोक्तमन्त्रपुष्पाञ्जलि समर्पयामि आत्मप्रदक्षिणोर्चि नमस्कारान् समर्पयामि छत्र चामरादि सर्व उपचाराणि समर्पयामि अनया यथाशक्तर्चन भगवान् दुर्वात्मः सुन्दरी गणपति अर्पणमस्तु अपरासहस्राणि क्षमन् दास इति मां मत्वा दुवा क्षमस्व गणाधिपगजानन गणेशाय नमः योजना గణపతి స్తోత్రం కోటి సూర్య కూర్యమ్రాభ నిర్విఘ్నం గురు మే దేవాదా గణాధిపత స్మరామి దేవం వక్రతుండం మహాబలం షడక్షరం కృపా సింధుం నమామి ఋణముక్త ఏకాక్షరం ఏకదంతం ఏకం బ్రహ్మ సనాతనం एकमेव द्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पेतवर्णं पेतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृण्वहरं स्तोत्रं यः పఠేన్నర షణమాసాభ్యాంతరేణైవ ఋణముక్తో భవిష్యతి ఈ యొక్క రుణ విమోచన గణపతి స్తోత్రాన్ని సాయంత్రం సూర్యాస్తమయం తరువాత ప్రతి నిత్యం గనుక పారాయణ చేసినట్లయితే ఎటువంటి రుణ బాధలున్నా కూడా త్వరలోనే తీరి ఆర్థిక ఇబ్బందులు లేనివారు కలుగుతారు కాబట్టి मरक्षम स्मरामि देवदेवेशं वक्रदण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं हे गदन्दम् एकं ब्रह्मसनातनम् एकमेवाद्वितीयं नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नारं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवेतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पेतवर्णं पेतगन्धानुलेपनं पेतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं दृण्वहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति गणाधिपतये नमः सुमुखश्चेकदनन्दश्च गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विकटविघ्नराजोगणाधिपह धूमकेतृगणाध्यक्षः फालचन्द्रोगजातनः वक्रदुण्डशुर्पगन्नो हेरम्बस्कन्दपूर्वजः षोडदयितानि नामानि यः पडे स्नुयादपि विद्यारम्भविवाहे च प्रवेश निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते प्रणाधिपते नमः नारदोवाच प्रणं यसिरसा देवं गौरीपुत्रं विनायकं भक्तावासस्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि सन्ध्यं यः पठेर्नरः न च विघ्नभयन्तस्या सर्वसिद्धिकलम्बरम् या थेलवते विद्यां धनार्धि लभतेय धनम् पुत्राधि लभतेय पुत्रात् मोक्षार्धि लभते गतिम् जपेत् गणपती स्तोत्रं षड्भिर्मासेभ फलं लभेत् संवत्सरेण सिद्धिं चा लभते नात्रसंशयः अष्टाभ्यः ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः श्री गणेशाय भवाय देवाय नमः सर्वाय देवाय नमः ईशानाय देवाय नमः पशुपतेर्देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महतो देवाय नमः गणाधिपतये नमो नमः